अभिवादने अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। गृहमन्त्री अमित शाहः झारखण्ड निर्वाचनेभ्यः भाजपा दलस्य प्रवर्तयेत् संकल्पपत्रम्। तिसृभिः जनसभाभिः विरोधिनः परास्तुं कुर्यात् असौ तत्र समाह्वानम्। विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य अद्य प्रभृति ऑस्ट्रेलिया सिंगापुर देशयोः यात्रा। देशद्वये भवेत् द्विपक्षस्तरीयसम्बन्धेषु विशेषचर्चानुष्ठानम्। भारतेन गृहमन्त्रिणी अमित शाहे केनडा देशस्य आरोपाः निरस्ताः। उच्चायोगस्य अधिकारी सविशेषमुक्तं गतः दायित्वशून्याचरणैः सम्बन्धाः देशद्वयगताः दुःस्थितिमात्रं स्पृशेयुः इति। कमला हैरिस डोनाल्ड ट्रम्प इत्येताभ्याम् उत्तरवर्तिनी कैरोलिना क्षेत्रे कृतः अन्तिमकालिकः निर्वाचनपरः प्रचारः। संयुक्तराज्य अमेरिका देशे तावत् राष्ट्रपतिपदस्य निर्वाचनं केवलं 2 दिवसदूरम्। अथ रोमहर्षणस्थित्यां प्राप्ता मुम्बई निकषस्पर्धा। तृतीये दिवसे न्यूजीलैंड दलम् अद्य द्वितीयपर्याये स्वीये नवस्तोभानां हानिपुरस्सरम् 170 धावनाङ्केभ्यः अग्रे क्रीडनाय अवतरेत्। अधुना यावत् न्यूजीलैंड दलं 43 धावनाङ्कैः अग्रे। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी देशस्य जनान् कांग्रेस दलस्य प्रायोजितानां मिथ्या प्रतिज्ञानां संस्कृतेः सावधानं स्थातुं परामृष्टवान्। असौ सामाजिकान्तर्जालपटले एक्स इत्यत्र लिखितवान् यत् देशस्य जनैः कांग्रेस दलस्य प्रायोजित मिथ्या प्रतिज्ञानस्य संस्कृतेः सावधानं स्थेयं स्यात्। सद्यः एव वयं दृष्टवन्तः यत् कथं हरियाणास्थजनाः तेषाम् असत्यं तिरस्कृतवन्तः। अथ स्थिरप्रगत्युन्मुखाय कार्यप्रतिबद्धाय च प्रशासनाय प्राधान्यं दत्तवन्तः। सम्पूर्णे भारते बोधः अयं वर्धमानः अस्ति यत् कांग्रेसदलाय मतदानं कुशासनाय दुरर्थव्यवस्थायै अपारलुण्ठनाय च मतदानमात्रं भवति। भारतस्य जनाः विकासं प्रगतिं च इच्छन्ति न तु पुरातनविधिमात्रम् इति। कर्णाटक प्रशासनम् आर्थिकसङ्कटं सम्मुखीकरोति। एतस्मिन् काले कांग्रेसदलस्य राष्ट्रीय अध्यक्षः मल्लिकार्जुन खड्गेः दलस्य नेतॄन् प्रशासनं च सभर्त्सनं परामृष्टवान्। तेन स्पष्टमुक्तं यत् तावदेव वक्तव्यं यावत् प्रशासने सङ्घटिते सति दातुं पूरयितुं वा शक्येत, अन्यथा प्रशासनमेव अधोमुखं सत् पतितं भवेत् इति। वस्तुतः खड्गेः बेङ्गलूरुनगरे निर्वाचनाभियाने कांग्रेसदलस्य घोषणापत्रगतबिन्दुषु चर्चां करोति स्म। तेन उक्तं यत् भवन्तः कदापि कर्णाटकाय 5 नियतवचोदानं कृतवन्तः। भवन्तः एव वीक्ष्य महाराष्ट्रे अपि अस्माभिः तथा कृतम्। अद्य भवन्तः एव कथितवन्तः यत् अधुना तेषु एकं वचनं निरसनीयतां गच्छति इति धिक्। एवं प्रतीयते यत् भवन्तः वार्तापत्राणि न पठन्ति, किन्तु अहं पठामि। अतः ब्रवीमि यत् वयं कर्णाटकप्रशासनस्य एव कार्यक्रमान् महाराष्ट्रे पुनर्विधातुं कार्यं कुर्मः। अहं महाराष्ट्रस्य कांग्रेसदलस्य नेतॄन् परामृशामि यत् 5, 6, 7 उत 8 वा नियतवचोदानजातं न ख्यापनीयम्। एतदपेक्षया तदेव कथनीयं यद्धि भवताम् आर्थिकसङ्कल्पनायाः अनुरूपमेव स्यात्। कांग्रेसदलीयाध्यक्षस्य मल्लिकार्जुन खड्गे इत्यस्य प्रतिभूतिविषयकात् परामर्शवचनात् पश्चात् भाजपा इत्येतेन दलेन सन्ततं वाक्प्रहाराः तीव्रीक्रियन्ते। ह्यः भाजपादलीयः प्रवक्ता सुधांशु त्रिवेदी कांग्रेसदलं वाचा प्रहृतवान्। असौ साक्षेपं कथितवान् यत् यत्र यत्र कांग्रेसदलं प्रशासनं प्राप्नोति तत्र तत्र तद् आह्वानानि विपरीतानि एव आनयति इति दुःस्थितिः। कांग्रेस अपने किसी भी प्रॉमिस को कभी भी फुलफिल नहीं कर पाई और जब जब वो सत्ता में आते हैं तो उस प्रदेश के लिए और देश के लिए आर्थिक चुनौतियां लेके आते हैं। हाल ही में उनकी सरकार
जिन राज्यों में है उनमें करीब करीब 1.5 साल हो गए। कर्नाटक में आप जाके चेक कर लीजिए, कर्नाटक में 2021-22 में जो इन्वेस्टमेंट था वो 1,63,000 करोड़ था, अब 54,000 करोड़ पे आ गया। हिमाचल में आप याद करिए कि इन्होंने क्या दावा किया था कि हम पेट्रोल और डीजल के दाम कम कर देंगे, आते ही 3-3 रुपए बढ़ा दिए। और उसके बाद क्या स्थिति हो गई कि सरकार के पास कुछ ही दिनों में इतना पैसा भी नहीं रह गया कि वो सही ढंग से सैलरीज भी दे सके। सुधांशु त्रिवेदीवर्यः उक्तवान् यत् कांग्रेसदलम् अवाप्त प्रशासनं सत् राजकोषमात्रं रिक्तं करोति, न परं साधारणजनार्थं सौविध्यादिकं समुपकल्पयति इति। बात यह है, कुछ लोग ऐसे होते हैं जिसमें कांग्रेस पार्टी और विपक्षी दल प्रमुख हैं, जिनके दिमाग इतने खाली होते हैं कि सत्ता में आने पर खजाना खाली कर देते हैं और इसके बावजूद जनता को वांछित व्यवस्था उपलब्ध नहीं करा पाते। महाराष्ट्रे निर्वाचनपरा उष्णता वर्धते, तत्र आरोप-प्रत्यारोपक्रमः तीव्रतरः जायमानः। एतन्मध्ये महाराष्ट्रस्य मुख्यमन्त्री एकनाथ शिन्दे इत्यसौ विपक्षं सबलं प्रहृतवान्। मुख्यमन्त्री मल्लिकार्जुन खड़गे इत्यस्य आर्थिकपत्राधारेण नियतवचोदानस्य घोषणा इत्यस्मिन् विषये उक्तवान् यत् कांग्रेसदलं दानं न अपितु नयनमात्रमेव जानाति। क्योंकि देने की उनकी नीयत नहीं है, देने का कभी उनको पता नहीं, उनको लेने का पता है कांग्रेस को। और उनको ये मालूम है, एक बार राजीव गांधी जी ने कहा था केंद्र 1 रुपया देता है तो जो एंड यूज़र है जो उसको 15 पैसे मिलते हैं। मतलब करप्शन कितना है, 85%। हमारे मोदी जी 1 रुपया भेजते तो पूरा 1 रुपया बंदा हमारे डीबीटी में जाता है। तो उन्होंने देना सीखा नहीं है। और दूसरी बात, हमने पूरा आरबीआई, केंद्र सरकार सबकी गाइडलाइन फॉलो की है। हमने जीडीपी के 25% लोन उठा सकते हैं, हमारा लोन 17.5 है। हम एफआरबीएम के 3% से अंदर है। हर गाइडलाइन को हम फॉलो करते हैं, कोई वायलेशन हमने नहीं किया है। अथ उद्धव समूह संबद्धस्य शिवसेनादलस्य सांसदस्य अरविंद सावन्तस्य शाइनी एनसी इत्येतामालक्ष्य विवादास्पद वक्तव्ये मुख्यमंत्री उक्तवान् यत् भगिन्याः विषये एतादृशं वक्तव्यं दुर्भाग्यपूर्णमस्ति, एतस्य यावती निन्दा स्यात् तावती एव न्यूना वस्तुतः इति। दुर्भाग्यपूर्ण बात है एक बहन के बारे में ऐसी बातें करना, ये बहुत ही निंदाजनक है। इसकी कितनी निंदा करें उतनी कम है। बाला साहब ठाकरे जी के विचार वाले कहते हैं, और विचार कैसे है देखो, बाला साहब ठाकरे जी अभी रहते तो सही में मुंह तोड़ देते। इनकी फितरत ही है ऐसी। हम गुवाहाटी में तब भी ऐसे ही उन्होंने बदनाम किया था हमारे महिलाओं को, हमारे बहनों को। झारखण्डस्य निर्वाचनरणं जेतुं समस्तपक्षविपक्षिदलैः स्वसमस्ता शक्तिः प्रयोजिता अस्ति। राज्ये नेतॄणां निर्वाचनपराः जनसभाः तीव्रतया भवन्ति। एतस्यामेव श्रृङ्खलायां गृहमन्त्री अमितशाहः झारखण्डनिर्वाचनेभ्यः भाजपादलस्य सङ्कल्पपत्रं प्रवर्तयेत्। एतदवसरे झारखण्डस्य भाजपादलीयः प्रभारी शिवराज सिंह चौहानः, सह प्रभारी हेमंता बिस्वा शर्मा, प्रदेशाध्यक्षः बाबूलाल मरांडी इत्यसौ च उपस्थिताः स्युः। वस्तुतः भाजपादलं झारखण्ड विधानसभा निर्वाचनेभ्यः प्रागेव 5 प्रणान् प्रावर्तयत्, यत्र 5 प्रतिज्ञानानि सन्ति। मन्यते यत् सङ्कल्पपत्रमपि 5 प्रणान् परितः स्यादिति। अतः अनन्तरम् अमितशाहः अद्य तिसृभिः जनसभाभिः विरोधिनः परास्तुं समाह्वानं कुर्यात्। आभिः भाजपादलस्य प्रत्याशिभ्यः मतदानं कर्तुम् आग्रहः भवेत्। कैनडा देशस्य मन्त्रिपक्षतः केन्द्रीयगृहमन्त्रिणम् अमितशाहं विरुध्य सततम् आरोपाः विधीयन्ते स्म, यदाश्रित्य भारतेन महती आपत्तिः प्रकटिता। भारतेन तत्रत्योच्चायोगस्य प्रतिनिधिः निर्दिष्टः। विदेशमन्त्रालयस्य प्रवक्ता रणधीर जायसवालः कथितवान् यत् गृहमन्त्रिणी तेषां मन्त्रिणः मॉरिसन् इत्येतस्य टिप्पण्यः निराधाराः सन्ति।
असौ स्पष्टतया सन्देशे उक्तवान् यत् दायित्वशून्याचरणैः देशद्वयगताः सम्बन्धाः तु दुःस्थितिं स्पृशेयुः इति। बांग्लादेशे गते ऑगस्ट मासे जाते तत्रत्य प्रशासन विरोधी प्रदर्शनपरासु घटनासु अधिकहिंसाकारणात् अनेके जनाः मारितं गताः आसन्। वस्तुतः एतासां हिंसाचरणपराणां घटनानाम् अत्यधिककुप्रभावः तत्रत्येषु अल्पसंख्याकेषु हिन्दुजनेषु दृष्टिं गतः अस्ति। तत्र बांग्लादेशे निवसन्तः अल्पसंख्याकाः हिन्दुजनाः एषु दिवसेषु स्वीयान् साधारणाधिकारान् उद्दिश्य शान्तिपूर्णं मार्गप्रदर्शनं विहितवन्तः। प्रदर्शनकारिणां हि एतेषां याचना एषा यत् तेषु जायमानाः हिंसाचारपराः घटनाः अवरोधनीयाः, येन बांग्लादेशे निवसन्तः सर्वे हिन्दुजनाः सन्यायं समानाधिकारान् प्राप्य सुखेन तिष्ठेयुः इति। संयुक्तराज्य अमेरिकादेशे तावत् राष्ट्रपतिपदस्य निर्वाचनं केवलं 2 दिवसदूरमस्ति। अथापि कमला हैरिस् डोनाल्ड ट्रम्प इत्येताभ्याम् उत्तरवर्तिनी कैरोलिना क्षेत्रे अन्तिमकालिकः निर्वाचनपरः प्रचारः क्रियमाणः अस्ति। भारत न्यूजीलैंड दलयोः मध्ये क्रीड्यमानायाः क्रिकेट क्रीडायाः तृतीयायाम् अन्तिमायां च निकषस्पर्धायां तृतीयस्य दिवसस्य खेलावसानकाले न्यूजीलैंड दलेन स्वीये द्वितीये पर्याये नवसंख्याकक्रीडकानां हानिपुरस्सरं 170 धावनाङ्काः समर्जिताः। न्यूजीलैंड दलेन तावत् अधुना यावत् भारतं विरुध्य 43 धावनाङ्कानाम् अग्रत्वम् आसादितमस्ति। इतः पूर्वम् एतस्याः एव निकषस्पर्धायाः स्वकीये प्रथमे हि पर्याये भारतीयदलेन 63 धावनाङ्काः एव समर्जिताः। भारतस्य कृते शुभमन् गिल इत्येतस्य 90 धावनाङ्काः विशेषावधानं भजते। प्रियाः वार्तावली वीक्षकाः, समये अपि संस्कृतानुरागिणः भवन्तः वार्तावल्याः अभिनवाङ्कस्य पुनः प्रसारणम् अद्य दूरदर्शनसमाचारवाहिन्याः 21 स्थापनादिवसावसरे प्रातः 7 वादने एव द्रष्टुं शक्नुवन्ति। एतस्मिन् अङ्के अचिरादेव आयोजितं गतस्य अखिलभारतीयप्राच्यविद्यासम्मेलनस्य विवरणम् अथ तत्सम्मेलनसम्बद्धस्यैव विद्वद्वर्यस्य ससंस्कृतं साक्षात्काराङ्कनमपि द्रष्टुं शक्यते इति अवधेयम्। तावत् एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। वितर्कं निश्चयात् जयेत्। सम्मेलनमेतत् श्रीकृष्णस्य दिव्यसन्निधौ नैकेषां यतीनां महापुरुषाणां च भव्योपस्थितौ अभवत्। अस्माकं मठस्य मुख्य उद्देशः संस्कृतसाहित्यस्य वेदान्तसाहित्यस्य रक्षणमेव वर्तते।